ओम मुनित्रयं नमस्कृत्य स्तुतिः परिभाव्यते विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 48 पाठः गतपाठः प्रवृत्तः। तस्मिन् 48 पाठे वयं सर्वादौ तावत् स्वादिष्व सर्वनामस्थाने इति सूत्रं पठितवन्तः। यद्यपि पद्दन्नोमासन् नषसंयोषं दोषन् किञ्च कन्नुदन्नासञ्च प्रवृत्तिषु इति सूत्रगताः एव विचाराः क्रियमाणाः वर्तन्ते। तस्य सूत्रस्य विचारेषु एव अपेक्षितानां सूत्राणां तत्र यथा प्रक्रियाक्रमम् अस्माभिः तत्र स्पष्टीकरणं क्रियमाणं वर्तते, पठनं क्रियमाणं वर्तते। तत्र स्वादिष्वसर्वनामस्थाने इति सूत्रं पठितं। सूत्रस्यास्य तत्र कप्रत्ययावधिषु स्वादिष्वसर्वनामस्थानेषु परतः पूर्वं पदसंज्ञं भवति इति अर्थः अस्माभिः दृष्टः। ततश्च तत्र दत् अस् इत्यवस्थायां दत् इत्यस्य पदसंज्ञा प्राप्ता भवति इति अस्माभिः ज्ञातम्। ततश्च सा पदसंज्ञा तु नापेक्षिता, यतोहि पदाश्रितं पदान्तजष्ट्वकार्यं तत्र प्रवर्तेत जरां जषन्ते इत्यनेन। तेन दद् अस् ददः इति अनिष्टं रूपं स्यात्। तदर्थं तत्र पदसंज्ञायाः बाधसंज्ञा अस्माभिः आरब्धा यचिभम् इति। तस्य च सूत्रार्थः दृष्टः। यकारादिषु अजादिषु च कप्रत्ययावधिषु स्वादिषु असर्वनामस्थानेषु परतः पूर्वं भसंज्ञं स्यात् इति। तत्र विस्तरेण अस्माभिः चर्चा कृता। कप्रत्ययावधित्वम् अर्थात् नाम किं, स्वादयः के कुतः आरभ्य क्व यावद्भवन्ति, तेषु परतः तत्रापि सर्वनामस्थानसंज्ञकाः प्रत्ययाः तेषु न भवेयुः। अतः तत्र पूर्वं नाम तेषु परेषु ततः पूर्वं विद्यमानस्य तत्र भसंज्ञा भवति इति च अस्माभिः तत्र पठितम्। एवं च तत्र अस्माभिः दृष्टं यत् पदसंज्ञा न भवति, पदसंज्ञायाः भसंज्ञया एव तत्र बाधः कृतः भवति इति। परन्तु पदसंज्ञायाः भसंज्ञया बाधः भवति इत्यत्र कः नियमः, किं विनिगमकम् इति चेत् तत्र उक्तं यत् प्रकृते परत्वं भवति खलु भसंज्ञायाः, अतः अस्याः एव प्रवृत्तिः भवतु। परन्तु तत्र उक्तं पूर्वपक्षिणा यत् संज्ञाद्वयस्यापि समावेशः भवतु। कुतः बाध्यबाधकभावः इति। यतोहि तत्र कृत्सु वयं पश्यामः तव्यत्तव्यादीनां कृत्संज्ञा अपि भवति, कृत्यसंज्ञा अपि भवति। तथापि तत्र कृतसंज्ञां प्रबाध्य प्रवर्तते इति नास्ति खलु। तेषां कृतसंज्ञा अपि भवति, कृत्यसंज्ञा अपि भवति, संज्ञाद्वयमपि तत्र मन्यते। तद्वत् अत्रापि पदसंज्ञा अपि भवतु, भसंज्ञा अपि भवतु, एवं खलु इति कुतो न उच्यते इति चेत् न, तथा न। सर्वत्र सः नियमः नापेक्षितः। कः नियमः? यत् संज्ञाद्वयस्यापि समावेशः भवेत् इति। अत्र यदि संज्ञाद्वयस्यापि समावेशः स्यात् तर्हि पदसंज्ञया दत् इत्यस्य तकारस्य पदान्ततकारमाश्रित्य जष्ट्वकार्यं स्यात्। तस्य स्थाने दकारादेशः स्यात्। दद् अस् ददः इत्यादीनि अनिष्टानि रूपाणि च तत्र स्युः इति। समीचीनम्। ततः तत्र एवं रीत्या आक्षेपे कृते तत्र
सूत्रान्तरम् अस्माभिः आरब्धम् आकडारादेका संज्ञा इति। नाम प्रथमाध्यायस्य चतुर्थपादस्य प्रथमसूत्रात् नाम इदमेव आकडारादेका संज्ञा इतः आरभ्य कडाराः कर्मधारयः इति सूत्रात् पूर्वं तत्र कडार् इति शब्दः यत्र दृश्यते स च तस्मिन् सूत्रे एव दृश्यते। ततः पूर्वं यदि विहितासु संज्ञासु संज्ञाद्वयं ततोपि अधिकं वा एकत्र एव प्राप्तं भवति तर्हि तासु एका एव भवतु, या च परः अपि च अनवकाशः, यस्याः क्वापि अवकाशो न भवति सा। समीचीनं। तर्हि अस्मिन्नेव सन्दर्भे अस्माभिः विमर्शः क्रियमाणः वर्तते। यद्यपि सूत्रं सूत्रार्थः च अवगतः एव, परन्तु तत्र व्याख्यायां केचन विशिष्टाः विचाराः क्रियमाणाः वर्तन्ते। तत्र उक्तं व्याख्यायाः गतपाठस्य अन्ते व्याख्यायाम् इत्थमस्माभिः पठितं प्राकडारादिति कडारशब्दस्तु नोत्रावधिः। नाम कडारशब्दः उत्तरावधिः तत्र नास्ति। कुतः? कडाराः कर्मधारये इति कडारशब्दस्य उत्तरावधित्वे अधिकलाभः। अत्र उत्तरावधित्वे तस्य अधिकः अनपेक्षितः च लाभः, अर्थात् सम्प्राप्तिः भवति अनपेक्षिता। अतः कडारशब्दः एकसंज्ञाधिकारे नान्तर्भवति। एवं खलु इति तत्र प्रतिपाद्यमानं वर्तते, प्रतिपादितं च। इतः अग्रे अस्माभिः इदानीं व्याख्या ग्राह्या वर्तते। एतावानेव च विषयः अस्माभिः अजन्तपुल्लिङ्गप्रकरणस्यास्य गते पाठे 48 पाठे पठितः। अधुना तावत् अजन्तपुल्लिङ्गप्रकरणस्यास्य 49 पाठः अथवा 49 पाठः तत्र भवति आरब्धः। एवं खलु? स च एवं तत्र अग्रे पङ्क्तिः अस्ति प्राकडारादित्युत्तरं तत्पुरुषः द्विगुश्चेत् इति। अग्रे उक्तं संज्ञाद्वयसमावेशो हि चकारः इति। नाम अत्र एका एव संज्ञा भवति। अभिप्रायः कः? एका एव अत्र काचित् संज्ञा भवति। यदि सर्वस्याः अपि संज्ञायाः समावेशः अत्र स्यात् तर्हि तदेव प्राकडारात् इति पठित्वा तदनन्तरं मध्ये एव नाम एकसंज्ञाधिकारे एव एतत् सूत्रद्वयं पठ्यते। तत्पुरुषः द्विगुश्च इति। तत्पुरुषः द्विगुः संज्ञाद्वयं क्रियते। तत्पुरुषः एकः, द्विगुः संख्यापूर्वो द्विगुः इति अग्रे उच्यते। तत्र द्विगुश्च द्विगुः अपि तत्पुरुषसंज्ञकः भवति इति। संख्यापूर्वस्य तु द्विगुत्वं भवति इति। एवं खलु? यदि अस्मिन् एकसंज्ञाधिकारे संज्ञाद्वयस्यापि ग्रहणं भवति स्म तर्हि द्विगुश्च इति सूत्रे चकारग्रहणं न करोति स्म इत्यर्थः। वा न वा? तत्पुरुषः ततः कथयति स्म द्विगुः तावदेव इत्येव कथयति स्म। तर्हि द्विगुस्थले पञ्चगवधनः इत्यादि द्विगुस्थले अथवा पञ्चगवम् इत्यादि द्विगुस्थले तस्य तत्पुरुषसंज्ञा अपि भवति स्म, द्विगुसंज्ञा अपि भवति स्म, क्लेशः एव न भवति स्म। संज्ञाद्वयमपि भवति स्म, स्वयमेव भवति स्म। चकारग्रहणं तत्पुरुषसंज्ञायाः ग्रहणार्थं यत् कृतं द्विगुश्च इति सूत्रे तर्हि तस्य तु ग्रहणस्य प्रयोजनमेव न भवति स्म। वा न वा? चकारग्रहणस्य तु यत्किमपि प्रयोजनमेव न भवति स्म। चकारग्रहणं किमर्थं? तत्पुरुषसंज्ञा अपि भवतु संज्ञकस्य कस्यचित् शब्दस्वरूपस्य द्विगुसंज्ञा अपि भवतु संख्यापूर्वस्य, पुनश्च तत्पुरुषसंज्ञा अपि भवतु।
एतत् सूत्रमस्ति द्वयं पृथक् तत्पुरुषः द्विगुश्च अष्टाध्याय्याम् एकसंज्ञाधिकारे एव भवद्भिः एतद् द्रष्टुं शक्यते द्रष्टव्यमपि च अवश्यम् अष्टाध्याय्यं पुरतः संस्थाप्य अधिका स्पष्टता भवति एवं खलु तर्हि प्रकृते तन्नाम यः द्विगुः वर्तते सः तत्पुरुषसंज्ञकोऽपि भवति संज्ञाद्वयं तत्र भवेत् तादृशसमासविशेषस्य द्विगुसंज्ञा अपि तत्पुरुषसंज्ञा अपि अतः तत्र तत्पुरुषसंज्ञा अपि भवतु परन्तु तत्पुरुषसंज्ञा द्विगोः न प्राप्यमाणा आसीत् आकडारादेका संज्ञा इति नियमबलात् नियमकारणात् अत एव चकारग्रहणं द्विगुश्च इत्यत्र कृतम् इदमेव ज्ञापयति किं यत् प्रकृते संज्ञाद्वयं न भवति एका एव काचित् संज्ञा भवति तदेव अग्रे उक्तं संज्ञाद्वयसमावेशार्थो हि चकारः इति अग्रे कथयति तत्र एकसंज्ञायाः नियम अप्रवृत्तौ किं तेन नाम एकसंज्ञायाः नियमस्य प्रवृत्तिः यदि न स्यात् तत्पुरुषः द्विगुश्च इत्यादौ अपि वा न वा तर्हि किं तेन तर्हि चकारग्रहणेन किम् एवं खलु अपि च तत्पुरुषः द्विगुश्च इति कडारशब्दात् पूर्वं नाम कडाराः कर्मधारये इत्यतः पूर्वम् एतत् सर्वम् एतत् सूत्रद्वयमपि पठितं वर्तते नाम ततः पूर्वम् एकसंज्ञाधिकारः प्रवर्तते इति एवं खलु परन्तु कडारशब्दस्य तु तत्र अन्तर्भावः नास्ति कुतः निष्प्रयोजकं प्रयोजनमेव किमपि नास्ति वा न वा एवं खलु अतः प्रकृते एकसंज्ञाधिकारे अयमेव नियमः कः यत् एका एव काचित् संज्ञा भवति तावदेव संज्ञाद्वयं भवितुं नार्हति यत्र संज्ञाद्वयम् अपेक्षितं भवति तत्र सूत्रकारः स्वयं किमपि अतिरिक्तं वचनं करोति यतः द्विगुश्च इत्यत्र चकारस्य ग्रहणं कृतं नाम तत्पुरुषस्यापि समावेशः भवति चकारग्रहणसामर्थ्यात् आकडारादेका संज्ञा इति नियमः तत्पुरुषद्विगुविषये न प्रवर्तते तस्य तत्पुरुषसंज्ञा अपि भवति द्विगुसंज्ञा अपि भवति इति भावः समीचीनं तदेव च उक्तं तत्रैकसंज्ञायाः नियम अप्रवृत्तौ किं तेन किम् इति नाम चकारग्रहणेन किम् अतः कडारः इत्यतः पूर्वम् एकसंज्ञाधिकारः न प्रवर्तते इति स्वयम् अपि अग्रे गत्वा चकारादिग्रहणेन सूत्रकारेण ज्ञापितं वर्तते इति भावः अत्रत्य प्रसङ्गस्य नियमस्तु आरब्धः एव आकडारादेका संज्ञा इत्यादि समीचीनम् अग्रे कथयति नन्वस्त्विह एकैव संज्ञा नाम अत्र काचित् एका एव संज्ञा भवतु नाम वा न वा तथापि विनिगमनाविरहात् नाम विनिगमनस्य अविरहात् भसंज्ञैवेति कुतो लाभः इति नाम विनिगमनाविरहात् नाम विनिगमनस्य कस्यचित् सङ्केतविशिष्टस्य अथवा नियमविशिष्टस्य विरहात् अविरहात् अत्र विनिगमनस्य अविरहः नाम अपार्थक्यं वर्तते विनिगमनाविरहात् भसंज्ञा एव इति कुतो लाभः नाम भसंज्ञा एव भवति इति कुतः उच्यते भवता वा न वा वस्तुतः विनिगमनविरहात् इति वक्तव्यं विनिगमन अविरहात् कुतः यदि विनिगमनस्य
अविरहत्वं भवेत् तर्हि तु भसंज्ञा स्पष्टतया ज्ञायेत अत्र विनिगमनम् अस्ति। अतः अस्य भसंज्ञा एव अत्र भविष्यति, अस्मिन् विषये विनिगमनं वर्तते। एवं खलु। अथवा व्याख्यातुः भिन्ना काचित् विवक्षा वा, विनिगमन अविरहात्, न विरहः अविरहः, नाम विनिगमनस्य सत्त्वम् इत्यर्थः। नाम विनिगमने सति, विनिगमने नाम तद् ज्ञापनविशेषे सति, ज्ञानविशेषे सति, एवं खलु। भसंज्ञा एव कुतो भसंज्ञा एव इति कुतः लाभः, नाम अयमर्थः कुतः प्राप्यते, अर्थात् अत्र भावं कथयामि। नाम संज्ञाद्वयं प्राप्तम्, एवं खलु। तर्हि तत्र संज्ञाद्वये किञ्चन काचित् एका संज्ञा भवतु इत्येव खलु सूत्रेण उच्यते। आकडारात् एका संज्ञा का भवतु इति तु न खलु उच्यते। संज्ञाद्वये अपि का संज्ञा भवतु इति तु न खलु उच्यते, वा न वा। तर्हि तत्र उच्यते तदेव का संज्ञा भवतु इति न उच्यते। अतः भसंज्ञा एव कुतः, पदसंज्ञा एव विधीयताम्। एका एव खलु काचित् संज्ञा। भवान् वदति मया एका एव भसंज्ञा कर्तव्या, अहं वदामि नैव, मया एका एव पदसंज्ञा कर्तव्या। भसंज्ञा एव कर्तव्या इत्यत्र किं विनिगमकम्, कथं ज्ञायते भसंज्ञा एव अत्र कर्तव्या इति भावः, एवं खलु। अतः व्याख्यातरा यदुक्तं विनिगमनाविरहात्, तत्र प्रायः विनिगमनविरहात् इति वक्तव्यमिति मम भाति। विनिगमनस्य विरहात्, अर्थात् एकप्रकारेण विनिगमनस्य अभावात्, एवं खलु। भसंज्ञा एव अत्र भवति इति कुतो लाभः, नाम इदं कथं ज्ञायते इच्छेत् तत्र कथयति, तदेव कथयति। तदा तत्राह या परा अनवकाशा चेति, मूले उक्तं खलु तद्विषये पूर्वमपि ईषत् चिन्तितं, विस्तरेण तु अधुना चिन्त्यते। या परा अनवकाशा चेति कथयति, विरोधाभावेन, नाम विरोधस्य अभावः वर्तते, उभयोः मध्ये यः कोऽपि विरोधः तु न दृश्यते खलु तथा, वा न वा। विरोधाभावेन विप्रतिषेधसूत्रस्य सामान्यात् विशेषबलीयत्वस्य चाप्रवृत्तावपि, खलु। नाम विरोधः भावेन, नाम अत्र विरोधः नास्ति, संज्ञाद्वयेऽपि कश्चन इति कृत्वा विप्रतिषेधसूत्रः, नाम विप्रतिषेधे परं कार्यं। सामान्यात् विशेषबलीयत्वस्य, नाम सामान्यापेक्षया विशेषस्य बलीयत्वं भवति, तस्य विशेषबलीयत्वस्य च अप्रवृत्तावपि, नाम अप्रवृत्तौ सत्यामपि, नाम विप्रतिषेधे परं कार्यम् इत्यनेन तदा एव निर्णयः खलु कर्तव्यः यदा तुल्यबलविरोधो भवति। अत्र तु तुल्यबलविरोधस्तथा न दृश्यते खलु। यथा संज्ञाद्वयसमावेशः क्वचिदेकस्मिन् स्थले कश्चन विरोधः इति न चिन्त्यते, अत एव तत्र तव्यत्तव्यानीयर् इत्यादीनां कृतसंज्ञा अपि भवति, कृत्यसंज्ञा अपि भवति, एवं खलु। तदुच्यते सामान्यात् विशेषबलीयत्वस्य च अप्रवृत्तावपि परत्वनिरवकाशत्वयोः, खलु। नाम परत्वं यद् भवति, निरवकाशत्वं च यद्भवति, तयोः अन्यत्र बलवत्वेन दृष्टत्वात् इहापि, एवं खलु, ताभ्यां व्यवस्था युज्यते इति भावः। नाम अप्रवृत्तावपि, कस्य अप्रवृत्तावपि, नाम विप्रतिषेधे परं कार्यम् इत्यस्य अप्रवृत्तावपि परत्वनिरवकाशत्वयोः अन्यत्र बलवत्वेन, खलु। नाम परत्वस्य अन्यत्र बलवत्वं भवति, अथवा निरवकाशत्वात् तस्याः अन्यत्र बलवत्वं भवति। अन्यत्र नाम उदाहरणेषु बलवत्वेन दृष्टत्वात् इहापि ताभ्यां व्यवस्था युज्यते इति भावः इति, एवं खलु। नाम ताभ्यां काभ्यां परत्वेन निरवकाशत्वेन च,
परत्वं यस्य भवति तस्य बलीयस्त्वं भवति खलु, निरवकाशत्वं यस्य भवति तस्य बलीयस्त्वं प्रतिपाद्यते खलु, यस्य सूत्रस्य क्वापि अवकाशः एव न भवति तस्य आदौ प्रवृत्तिः भवति इत्युच्यते वा न वा। तत्र उक्तं परत्वनिरवकाशत्वयोः अन्यत्र बलवत्वेन दृष्टत्वात् इहापि ताभ्यां नाम परत्वनिरवकाशत्वाभ्याम् अर्थात् यस्याः संज्ञायाः परत्वं भविष्यति यस्याश्च निरवकाशत्वं निरवकाशः नाम अन्यत्र क्वापि अवकाशः एव नास्ति तर्हि अत्रापि यत्र अवकाशः अस्ति तत्रापि यदि प्रवृत्तिः नास्ति तर्हि तु तद्विधानमेव व्यर्थं खलु इति चेत् व्यर्थं सत् तद्विधानं ज्ञापयति अत्र अस्य प्रवृत्तिः भविष्यत्येव इति भवत्येव इति एवं खलु। इति भावः नाम तद् अप्रवृत्तावपि एतावत्पर्यन्तं तद् प्रतिषेधसूत्रस्य प्रवृत्तिः न भवति, तस्य सूत्रस्य अप्रवृत्तौ अपि इति उच्यते। एवं किल परत्वनिरवकाशत्वयोः अन्यत्र बलवत्वेन दृष्टत्वात् इहापि ताभ्यां व्यवस्था युज्यते इति भावः। परत्वनिरवकाशत्वाभ्याम् अत्रापि नाम संज्ञानां विषये अपि तुल्यबलविरोधाभावे सत्यपि व्यवस्था युज्यते नाम युज्यते वक्तुं शक्यते इति भावः अस्य कस्य या परा अनवकाशः च। अन्यथा कथं निर्णयः कर्तव्यः? आकटारादेका संज्ञा इति उक्तं सत्यं, परन्तु तत्र प्राप्तयोः द्वयोः संज्ञयोः का संज्ञा भवतु, पूर्वसंज्ञा वा अनन्तरं विद्यमाना संज्ञा वा इति तु न उक्तं। तर्हि अन्यत्र यथा विधानं स्वीक्रियते आचार्येण तद्वत् अत्रापि अस्माभिः प्रतिपाद्यते। अन्यत्र किं करोति? अन्यत्र सः तुल्यबलविरोधे सति परशास्त्रस्य बलीयस्त्वम् इत्युच्यते इति कथयति। अत्र यद्यपि तुल्यबलविरोधः नास्ति तथापि अत्र वयं तद्वदेव अत्रापि परत्वमेव अङ्गीकुर्मः अथवा पश्यामः यत् अस्य निरवकाशत्वमस्ति वा इति। निरवकाशत्वमस्ति वा यदि तर्हि अपि तस्याः संज्ञायाः एव तत्र प्रवृत्तिः मन्यते इति भावः। एवं खलु अग्रे उच्यते द्वयोः सावकाशयोः परासंज्ञा बलवती। एवं खलु नाम यदा तु द्वयोः अपि अन्यत्र स्थले नाम एकत्र स्थले प्राप्तयोः संज्ञयोः समानरूपेण अन्यत्र स्थले अपि अवकाशः वर्तते। एवं खलु तर्हि तु विचार्यमाणे स्थले अथवा प्रकृतस्थले यत् संज्ञाद्वयं प्राप्तं वर्तते तयोः तत्र या परा भवति नाम अष्टाध्याय्याः क्रमे परत्वं यस्याः संज्ञायाः भवति सा संज्ञा बलवती भवति इत्युच्यते। एवं खलु ततः अन्यतरस्याः निरवकाशत्वे तु सैवेति बोध्यम् इति वा न वा। नाम अन्यतरस्याः नाम उभयोः मध्ये कस्याश्चित् यदि निरवकाशत्वं सर्वतः वर्तते नाम अत्रैव अवकाशः वर्तते अन्यत्र अवकाशः नाम नास्ति, अत्रैव नाम यत् तत् उदाहरणं तत्तत् समये यत् चर्च्यमानं भवति यथा प्रकृते अस्माभिः चर्च्यमानं वर्तते तत्रैव यदि अवकाशः वर्तते अन्यत्र निरवकाशत्वं वर्तते नाम अन्यत्र क्वापि अवकाशः एव नास्ति तर्हि तु तस्याः एव अत्र प्रवृत्तिः भवति। तर्हि सा पूर्वा भवतु वा परा भवतु वा या कापि वा भवतु। एवं खलु परतः वर्तते परन्तु अन्यत्र अवकाशः नास्ति तथापि तस्याः एव अत्र प्रवृत्तिः भवति। उभयोरपि अत्र प्रवृत्तिः वर्तते, उभयोः अन्यत्र चापि अवकाशः वर्तते तर्हि अपि परा एव तत्र प्रवृत्ता भवति। कदाचित् एवमपि भवितुमर्हति उभयोः अपि अन्यत्र सावकाशत्वं वर्तते परन्तु आम् उभयोः अन्यत्र सावकाशत्वं
एवम् उभयोः यदा सावकाशत्वं तदा तु परा एव प्रवर्तते इति एकः विषयः स्पष्टः खलु। कदाचिदेवं भवितुम् अर्हति, या पूर्वा संज्ञा वर्तते, नाम परापेक्षया पूर्वा या संज्ञा वर्तते तस्याः क्वापि अवकाशः एव नास्ति, अर्थात् निरवकाशत्वं यदि वर्तते तर्हि कदाचित् सा पूर्वा संज्ञा अपि भवितुम् अर्हति। कुतः? निरवकाशत्वात्, अवकाशः एव नास्ति इति कृत्वा, एवं खलु। तदेव उक्तम्। अन्यतरस्याः निरवकाशत्वे तु सैवेति बोध्यम्। अन्यतरस्य उभयोः काचित् एका अथवा उभयोः काचित् अन्या या वर्तते तस्याः यदि निरवकाशत्वं वर्तते तर्हि तु तस्याः एव प्रवृत्तिः भवति, नान्यस्याः इति भावः। एवं खलु। निरवकाशः सैवेति बोध्यम् न इति ज्ञातव्यम्। कथयति तत्र परा यथा, नाम परायाः बलीयस्त्वविषये उच्यमानं वर्तते। यद्यपि तदुदाहरणम् अस्माकमपि वर्तते अत्र। किं यदस्माभिः स्वीकृतं वर्तते, दत् अस् इत्यवस्थायां पदसंज्ञा अपि च भसंज्ञा अपि, संज्ञाद्वयस्य प्राप्तिः भवति इति खलु अस्माभिः स्वीकृतं वर्तते। एवं खलु। तर्हि तत्र उच्यते, नाम परा इत्यस्य इतोपि उदाहरणं, नाम तत्र परा इति या संज्ञा वर्तते तस्याः इतोपि बलीयस्त्वस्य उदाहरणं दीयमानं वर्तते। तत्र उच्यते, पश्यन्तु, धनुषा शरैर्विध्यति इत्यत्र एकं वाक्यं वर्तते। धनुषा शरैः विध्यति, वेधनं करोति। धनुषः सकाशात् निर्गताः ये शराः अर्थात् बाणाः, तैः बाणैः वेधनं करोति, लक्ष्यभेदनं वा करोति इति किञ्चन वाक्यं कथयति। इत्यत्र शराणां विश्लेषं प्रति अवधिभूतस्य एव धनुषः व्यधनं प्रति साधकतमत्वात् अपादानत्वे करणत्वे च प्राप्ते पराकरणसंज्ञा एव भवति। एवं खलु। अत्र किञ्चित् कारकस्य विषयः वर्तते, अतः अवधानेन शृण्वन्ति चेत् अवगमनं भवति। यद्यपि एते सर्वे विचाराः मूलेन, केचन विचाराः मूलेन चर्चिताः वर्तन्ते, परन्तु मूलस्पष्टतार्थं सम्बद्धाः इमे विचाराः अत्र सन्ति उच्यमानाः। सम्यक्। तर्हि किं कथयति, पुनः पश्यन्तु। धनुषा शरैः विध्यति इति वाक्यं कथयति शराणां विश्लेषं प्रति, नाम शराणां विश्लेषः यः वर्तते तत् प्रति अवधिभूतस्य, नाम भूतं किं वर्तते, धनुः वर्तते। यथा वृक्षात् पत्रं पतति, एवं किल। तर्हि पत्राणां विश्लेषं प्रति भूतः कः, वृक्षः, अतः तस्य अपादानत्वं खलु भवति। अपादानत्वात् पञ्चमी तत्र भवति। सम्यक्। तर्हि प्रकृते तादृश अवधिभूतम् अथवा तादृशः अवधिभूतः कः वर्तते, धनुः वर्तते, यस्मात् शराः निर्गच्छन्ति, शराणां विश्लेषः यस्मात् भवति। एवं खलु। तर्हि तत्र उच्यते अवधिभूतस्य एव धनुषः व्यधनं प्रति, नाम व्यधनक्रियाया प्रति वर्तते, व्यधनं प्रति साधकतमत्वात्, नाम वेदनं प्रति तस्य धनुषः साधकतमत्वं वर्तते, साधकतमं करणम् इति खलु उच्यते। साधकतमत्वात् अपादानत्वे करणत्वे च प्राप्ते, तर्हि तस्य अपादानत्वमपि प्राप्तं, करणत्वमपि प्राप्तं वा न वा। एवं किल। तत्र शराः ये वर्तन्ते तेषां शराणां विश्लेषं प्रति अपादानं वर्तते धनुः, वेधनक्रियाया वर्तते तस्यां क्रियायां साधकतमं भवति तद्धनुः एव वा न वा। तस्य धनुषः अपि साधकतमत्वं तत्र वर्तते, शराणां तु अस्ति एव, धनुषोऽपि वर्तते। तर्हि धनुषः संज्ञाद्वयं प्राप्तं, किम्, अपादानसंज्ञा करणसंज्ञा च।
कथित अपादानत्वे करणत्वे च प्राप्ते पराकरणसंज्ञा एव भवति। अष्टाध्याय्यां वयं पश्यामः ध्रुवमपायेपादानम् इति पूर्वं वर्तते। कारकेषु तत्र सर्वेषाम् अपि कारकाणाम् अपेक्षया पूर्वं प्रतिपाद्यते अपादानसंज्ञा। एवं खलु। तत्र करणसंज्ञा तु पश्चाद्वर्तते, साधकतमं करणं। तर्हि अत्र संज्ञाद्वय नाम धनुषः संज्ञाद्वयमपि प्राप्तम्, अपादानत्वमपि करणत्वमपि इति कृत्वा परा नाम आकडारादेका संज्ञा इति नियमवशात् परा या संज्ञा वर्तते, नाम एका एव संज्ञा भवति, परन्तु एकापि का इति चेत् या परतः विद्यमाना वर्तते। अष्टाध्याय्यां ध्रुवमपायेपादानम् इति अपादानसंज्ञाविधायकस्य क्रमः पूर्वम् आगच्छति। साधकतमं करणमिति करणसंज्ञाविधायकस्य शास्त्रस्य क्रमः पश्चादागच्छति। अतः परत्वं करणसंज्ञा एव भजते इति कृत्वा करणसंज्ञा एव भवति इति परसंज्ञायाः बलीयस्त्वस्य उदाहरणमिदम् उच्यते। इदानीम् अनवकाशसंज्ञायाः बलीयस्त्वस्य उदाहरणम् अग्रे दीयते। अपि च इदं मया पूर्वमेव उक्तं वर्तते। अनवकाशा संज्ञा अष्टाध्याय्याः क्रमे परा अपि भवितुम् अर्हति, पूर्वा अपि भवितुम् अर्हति। अनवकाशत्वं परतः विद्यमानायाः अपि भवितुम् अर्हति। नाम परापेक्षया पूर्वा या वर्तते संज्ञा तस्याः अपि अनवकाशत्वं तु भवितुम् अर्हत्येव। सम्यक्। तर्हि तत्र उच्यते अनवकाशा यथा कथयति उदाहरति तत्र अततक्षत् इति। अततक्षत् प्रायः तक्षधातोः तक्षयति इति णिजन्तस्य लुङि इदं रूपम् अततक्षत्। सम्यक्। तत्र कथयति अत्र तकारात् अकारस्य एवं खलु अततक्षत् नाम द्वितीयः यः तकारः दृश्यते खलु तस्य तकारस्य कथयति संयोगे गुरु इति गुरुसंज्ञा एव, नाम संयोगे गुरु इत्यनेन गुरुसंज्ञा एव भवति इति। कुतः कथयति अनवकाशत्वात् न गुरुसंज्ञा एव अनवकाशत्वात् भवति इति। नाम संयोगे गुरु इत्यनेन गुरुसंज्ञा या क्रियते तस्याः अत्रैव अवकाशः वर्तते। अत्र नाम क्व यदा संयोगः परतः भवति तत्रैव अवकाशो भवति, न तु लघुसंज्ञा वा न वा। लघुसंज्ञा तु न भवति, यतः तकारात् यः अकारः वर्तते सः ह्रस्वः अपि खलु दृश्यमानः वर्तते, ह्रस्वं लघु इत्युच्यते वा न वा। एवञ्च संयोगे गुरु इत्युच्यते। येन ह्रस्वं लघु इत्यस्य अत्र एव अवकाशः वर्तते इति तु नास्ति खलु। संयोगे परतः एव ह्रस्वविधानं नाम ह्रस्वः यः वर्तते तस्य लघुत्वं भवति इति तु वक्तुं न शक्यते खलु। ह्रस्वत्वस्य तु तत्र प्रवृत्तिः अस्ति एव यत्र अग्रे संयोगवर्णः न भवति, कमल इत्यादिषु जय चय इत्यादिषु शब्देषु। तत्र तस्मात् ह्रस्वात् परतः संयोगवर्णः नास्ति, अतः तस्य तत्रैव अवकाशः, तत् अन्यत्र सर्वत्र अवकाशः अस्ति एव खलु। परन्तु संयोगे गुरु इत्यनेन या गुरुसंज्ञा विधीयते सा गुरुसंज्ञा तु केवले संयोगे परतः एव वर्तते, अन्यत्र नास्ति। सा गुरुसंज्ञा तु केवले संयोगे परतः एव वर्तते, अन्यत्र नास्ति। ज्ञायते किल। अतः तस्याः अन्यत्र अवकाशः एव नास्ति, संयोगे परतः एव अवकाशः भवति। यत्र संयोगः परतः तत्रैव अवकाशः तस्याः। परन्तु लघुसंज्ञा विषये तथा तु नास्ति खलु। सा अत्रैव प्रवर्तेत इति नास्ति खलु। तस्याः कृते तु यत्र संयोगः परतः नास्ति तत्र सर्वत्र सुतराम् अवकाशः अस्ति एव खलु। अतः अत्र गुरुसंज्ञा या वर्तते सा अनवकाशः वर्तते, तस्याः अन्यत्र अवकाशः नास्ति। यद्यपि अष्टाध्याय्याः क्रमे गुरुसंज्ञाविधायकं सूत्रं संयोगे गुरु इति परतः भवति, परशास्त्रमेव तत्,
ह्रस्वं लघु इति पूर्वतः भवति, पूर्वशास्त्रमेव तत्। तथापि मया उक्तं पूर्वम्, अनवकाशत्वं परतः विद्यमानायाः अपि भवितुम् अर्हति, पूर्वं विद्यमानायाः अपि भवितुम् अर्हति। यद्यपि युज्यते स्म, यदि तादृशम् उदाहरणं व्याख्याता अत्र यच्छति स्म, यत्र पूर्वसंज्ञायाः अनवकाशत्वात् बलीयस्त्वस्य सङ्गतिः स्यात्। परन्तु सः अत्र संयोगे गुरु इति अनवकाशसंज्ञायाः यदुदाहरणं स्वीकुर्वन् अस्ति, तस्याः तु अष्टाध्याय्यामपि परत्वम् अस्ति एव। चतुर्थे पादे, प्रथमाध्यायस्य चतुर्थे पादे 11 सूत्रं भवति संयोगे गुरु। ह्रस्वं लघु इति 10 सूत्रं भवति, वा न वा? एवं चेत् परत्वात् एव तस्याः बलीयस्त्वं भवति स्म, परन्तु परत्वे सति तस्याः अनवकाशत्वमपि वर्तते, अन्यत्र अवकाशः नास्ति। एवमेव कदाचित् संज्ञायाः अपि अनवकाशत्वमस्ति चेत् तस्याः एव बलीयस्त्वं भवति इति, यदि तादृशं स्थलं किमपि अग्रे आगमिष्यति क्वचित् द्रक्ष्यामः। अस्तु, उच्यते तस्याः असंयोगे परे चरितार्थत्वात्, नाम संयोगः यत्र न भवति तत्र तस्याः नाम कस्याः लघुसंज्ञायाः तत्र चरितार्थत्वं वर्तते एव खलु। कथयति अतः सन्वल्लघुनी इति तत्र न प्रवर्तते। क्व अततक्षत् इत्यत्र सन्वल्लघुनि चङ्परेण ग्लोपे, एवं खलु। तत्र सन्वत्कार्यं भवति, सन्वत्कार्यं किं भवति, सन्वद्भावः भवति, तदा सनि यानि कार्याणि भवन्ति तानि एव अत्रापि भवन्ति। अततक्षत् इत्यादिषु तत्सर्वम् अग्रे वयं पठिष्यामः, सन्वल्लघुनि चङ्परेण ग्लोपे णिजन्तादिषु प्रकरणेषु तत्र वयं द्रक्ष्यामः। तथा चेत् अत्रापि यथा पाठयति तस्य अपि पठत्, तत्र अपि पठति इत्यत्र प्रथमपकारस्य ईकारः आगतः अस्ति खलु, सः सन्वद्भावकारणादागतः वर्तते। ततः सन्न्यतः इति सूत्रमेकमुच्यते, तेन इत्वं विधीयते प्रथम अकारस्य, ततः तस्य दीर्घादिकं च विधाय अपि पठति इत्यादीनि रूपाणि भवन्ति। अत्रापि अततक्षत् इत्यत्रापि एवं खलु, तकार नाम द्वितीयः तकारः यः वर्तते तस्मात् परतः अकारः, तस्य लघुसंज्ञा यदि अभविष्यत्, नाम संज्ञाद्वये समावेशे लघुसंज्ञा अपि यदि अभविष्यत्, तर्हि सन्वल्लघुनि, तत्र लघुनि इत्युक्तं, सन्वल्लघुनि चङ्परेण ग्लोपे इत्यनेन सूत्रेण लघुनि परतः, तत्र प्रथमतकारात् परतः विद्यमानस्य इत्वं स्यात्, तस्य दीर्घः स्यात्, अतितक्षत् इति अनिष्टः प्रयोगः स्यादिति भावः। तच्च सा च प्रक्रिया अस्माभिः विस्तरेण ण्यन्तादिषु प्रकरणेषु पठिष्यते इत्युक्तमेव। सम्यक्। नाम अततक्षत् इति इष्टं रूपं न लभ्येत यदि तत्र तकारोत्तरवर्तिनः अकारस्य लघुसंज्ञा उच्येत, परन्तु संयोगे परतः तस्याः गुरुत्वमेव भवति। अतः संज्ञाद्वयं यद्यपि प्राप्तं, सः अकारः ह्रस्ववर्णः इति कृत्वा ह्रस्वं लघु इत्यनेन तस्य लघुसंज्ञा अपि प्राप्ता, सः तस्मात् अकारात् परतः संयोगः वर्तते इति कृत्वा तस्य तत्र गुरुसंज्ञा अपि सम्प्राप्ता एव वर्तते, वा न वा? तर्हि गुरुसंज्ञा अपि यदि तस्य वर्तते तर्हि नाम तदेव गुरुसंज्ञा एव यदि तस्य वर्तते, लघुसंज्ञा नास्ति, नाम एका एव संज्ञा या परतः वर्तते, अपि च अनवकाशः वर्तते, यस्याः क्वापि अवकाशः एव नास्ति, तर्हि गुरुसंज्ञायाः सत्त्वे तु सन्वल्लघुनि चङ्परेण ग्लोपे इत्यस्य सूत्रस्य प्रवृत्तिः न भवति, तेन सन्न्यतः इत्यनेन प्रथमतकारस्य इकारः न भवति, तस्य दीर्घादिकमपि न भवति। अतः तत्र अतीतक्षत् इति अनिष्टं रूपम् अपि न भवति, अततक्षत् इत्येव अपेक्षितं रूपं भवति इति भावः। एवं किल। अतः तत्र संज्ञाद्वयसमावेशः यत्र अस्माकं पुरतः उपस्थितः भवति, तत्र अयं निर्णयः अवश्यं कर्तव्यः। नाम अनयोः संज्ञाद्वयम् अपि न भविष्यति, परन्तु सा एव संज्ञा भवति या अष्टाध्याय्याः क्रमे परशास्त्रत्वं भवति, भजते, अथवा पूर्वोत्तरयोः मध्ये उभयोः यस्याः संज्ञायाः अनवकाशत्वं भवति सा एव संज्ञा अत्र प्रवृत्तिम् अर्हति इति वा तत्र अस्माभिः मनसि कर्तव्यं भवति।
समीचीनं। कथयति अग्रे तेनेति। तेन मूले पश्यन्तु। तेन शसादावचि भसंज्ञैव इति। एवं खलु। न पदत्वं मूले दृष्टं। तेन कथयति तेन अनवकाशत्वेन। अत्र यद्यपि परत्वम् अपि वर्तते भसंज्ञायाः, परन्तु अनवकाशत्वमपि वर्तते, उभयमपि वर्तते, तदपि बुद्धौ स्थापनीयम्। परत्वमपि अस्त्येव, अनवकाशत्वमपि अस्ति इति भावः। वा न वा? भसंज्ञा परसंज्ञा, परन्तु तस्याः अवकाशः एव अत्र वर्तते। क्व? यदा यकारादिः अथवा अजादिः प्रत्ययः परतः भवति तदा भसंज्ञा ततः पूर्वं विद्यमानस्य भसंज्ञा भवति। एवं खलु। स्वादिषु सर्वनामस्थाने इत्यस्य तु बहुत्र अवकाशः वर्तते। यः कोऽपि स्वादिप्रत्ययः असर्वनामस्थानसंज्ञकः परतः अस्ति चेत् तेन पदसंज्ञा कर्तुं शक्यते। बहुत्र अवकाशः वर्तते, परन्तु भसंज्ञायाः तु अवकाशः अत्रैव वर्तते। यत्र यजादिः प्रत्ययः स्वादिः परतः वर्तते इति। अतः अनवकाशत्वात् भसंज्ञा एव इति मूले उक्तं। नाम प्रकृते भसंज्ञायाः एव प्रवृत्तिः भवति, न तु संज्ञान्तरस्य अर्थात् पदसंज्ञायाः तु अत्र प्रवृत्तिः न भवति इत्यर्थः। एवं किल। ततः अग्रे कथयति मूले पश्यन्तु। न पदत्वं तर्हि एका एव संज्ञा भविष्यति। इदानीम् अपरा संज्ञा तु निवृत्ता। का? पदसंज्ञा तु निवृत्ता। तर्हि पदसंज्ञा निवृत्ता, तर्हि अत्र इदमपि अवधानं भवन्तः कुर्युः। पदसंज्ञा यदि निवृत्ता तर्हि तस्य अयं नार्थः यत् स्वादिष्व सर्वनामस्थाने इति सूत्रं व्यर्थं। तदर्थं पठितं सुडनपुंसकस्य इति सूत्रं व्यर्थं न। तस्य बहुत्र अग्रे प्रयोजनं वर्तते। एवं खलु। पाशकल्पककाम्येषु इति वाच्यम् इति वार्तिकसमये अस्माभिः इदं पठितम् आसीत् पदत्वसम्पादनाय इति चिन्तयामि। अन्यथा अग्रिमप्रकरणेषु अपि तत्र भूयान् प्रयोगः अस्माभिः स्वादिषु सर्वनामस्थाने इत्यनेन या पदसंज्ञा क्रियते तया पदसंज्ञाकरणाय, नाम तस्याः संज्ञायाः उपयोगः पदसंज्ञायाः करणाय अस्माभिः पर्याप्तः प्रयोगः अग्रे स्वीकरिष्यते तत्र। एवं खलु। परन्तु सद्यः अत्र संज्ञाद्वयमपि प्रवृत्तम् आसीत्। तत्संज्ञाद्वये एकस्याः संज्ञायाः अस्माभिः निवारणं तत्र कृतम् इति भावः। अतः परा अनवकाशा च या संज्ञा वर्तते अत्र भसंज्ञा, तस्याः एव प्रवर्तनं भवति इति अत्र अस्माभिः स्फुटतया ज्ञातम्। समीचीनम्। अग्रे किं कथयति तत् पश्यन्तु। अत इति अतो जष्टुन् तत्तु पठितं कथयति अग्रे व्याख्याता अपि पदत्वाभावात् जष्टुन्नेत्यर्थः। नाम पदत्वं नास्ति इति कृत्वा जष्टुन् न भवति इति भावः। अतः मूले पश्यन्तु रूपं किमुक्तं दतः। तर्हि दत् अस् तकारः तथैव स्थितः वा न वा? तकारः तथैव स्थितः यदि, तर्हि दत् अस्मेलनं कर्तव्यं। दतस् सुप्रत्ययः सस्य रूपविसर्गे सति दतः। एवं खलु। पक्षे यत्र दतादेशः न भवति तत्र रूपं कथं दन्ताम् इति खलु तत्र रूपं भविष्यति वा न वा? ततः तृतीया विभक्तेः एकवचनं भवति। तत्रापि अजादिप्रत्ययः परतः वर्तते एव खलु। अतः तत्र कथयन्नस्ति पश्यन्तु मूले सिद्धं रूपम् उपस्थापयन् अस्ति। किं दता, तत्रापि एवमेव सर्वोपि विचारः वर्तते। जष्टुं प्राप्तं भवति पदसंज्ञाम् आश्रित्य, परन्तु पदसंज्ञायाः भसंज्ञया वादः क्रियते। पदसंज्ञा एव तत्र यदि न तिष्ठति तर्हि जष्त्वमपि तत्र न भवति इति भावः।
समीचीनम्। तर्हि दता, तर्हि तृतीयाविभक्तेः एकवचने रूपद्वयं। पद्दन्नो मास् इत्यनेन सूत्रेण दतादेशपक्षे दता इति रूपं, ददा नाम दत् इति आदेशः यस्मिन् पक्षे भवति तत्र दता, अन्यथा दन्तेन अकारान्तपुल्लिङ्गस्य अन्यथा तथैव तत्र प्रवृत्तिः ज्ञेया। समीचीनं। ततः द्विवचने, द्विवचनविषये कथयन् अस्ति, पश्यन्तु। जष्ट्वं दद्भ्यां, नाम ददादेशपक्षे यत्र तु ददादेशः नास्ति तत्र तु दन्ताभ्याम् इत्येव रूपं भविष्यति, परन्तु दत् इति आदेशः यस्मिन् पक्षे कृतः तत्र तु कथयति किं, जष्ट्वं दद्भ्यां। तर्हि तत्र जष्ट्वं कथं, तत्र जष्ट्वम् एतदर्थं यत् तत्र भसौन्यायै अवकाशः नास्ति। कुतः तदेव कथयति, व्याख्यातारं पश्यन्तु। दत् भ्याम् इति स्थिते स्वादिश्वसर्वनामस्थाने इति पदान्तत्वात्, एवं खलु, नाम स्वादिश्वसर्वनामस्थाने इत्यनेन पदसंज्ञा भवति, भसंज्ञा तु न भवति। कुतः, यकारादिः प्रत्ययः परतः नास्ति, न च अजादिः प्रत्ययोऽपि परतः वर्तते, एवं किल। कथयति पदान्तत्वात् झलां जशोन्तेति जष्ट्वम् इत्यर्थः। नाम झलां जशोन्ते इत्यनेन जष्ट्वं, नाम तकारस्य स्थाने दकारः आगच्छति, अतः दद्भ्याम् इति रूपं भवति। सम्यक्। यत्र यस्मिन् पक्षे दत् इति आदेशः न, तत्र तु दन्ताभ्याम् इति भवति इत्यपि स्मर्तव्यम्। अग्रे तत्र मूले उक्तम् इत्यादीति। समीचीनम्। अर्थात् नाम इत्यादीनि अन्यानि अपि रूपाणि अत्र बोद्धव्यानि इति भावः। एवं खलु, नाम तदेव बहुवचने दद्भ्यः दन्तेभ्यः, नैव तृतीया बहुवचने तु दन्तैः, पुनः दत् आदेशपक्षे दद्भिः इति, दते दते इति अग्रे व्याख्याता कथयन् अस्ति, तत् चतुर्थी विभक्तेः एकवचनं वर्तते। दते इति तदेव भसंज्ञा भवति, पदसंज्ञा न भवति, अतः जष्ट्वमपि न भवति, यतः अजादिप्रत्ययः परतः वर्तते ङे इति। अतः दत् ए दते, एवं खलु, भसंज्ञाया पदसंज्ञायाः बाधः क्रियते। कथयति इत्यादिरादिशब्दार्थः, नाम इत्यादिः आदि इत्यस्य शब्दस्य अर्थो भवति इति भावः। एवं खलु। तत्र इदानीम् आगच्छन्तु चतुर्थी विभक्तेः द्विवचने रूपद्वयं, दत् आदेशपक्षे दद्भ्यां, तदभावे दन्ताभ्यां, बहुवचने दत् आदेशपक्षे दद्भ्यः, अन्यथा दन्तेभ्यः इति। आगच्छन्तु पञ्चमी विभक्तेः एकवचने भसंज्ञा भविष्यति, अतः पदसंज्ञा न भविष्यति, अतः दतः इति रूपं दत् इति आदेशपक्षे, अन्यथा दन्तात्, द्विवचने दद्भ्यां, दता आदेशाभावपक्षे दन्ताभ्यां, बहुवचने दद्भ्यः आदेशाभावपक्षे ददादेशाभावपक्षे तत्र दन्तेभ्यः। सम्यक्। षष्ठीम् आगच्छन्तु, षष्ठ्यामपि तदेव खलु, दतः भसंज्ञा भविष्यति, पदसंज्ञा न भविष्यति, दतः द्विवचने न आदेशाभावपक्षे दन्तस्य, षष्ठी खलु, आम्, द्विवचने दतोः दन्तयोः, बहुवचने दतां दन्तानां, सप्तमी एकवचने दति दन्ते, द्विवचने दतोः दन्तयोः, बहुवचने। पश्यन्तु कथयति व्याख्याता तत्र, खरि च इति चर्त्वे दत्सु, नाम का स्थितिः भवति, दत् सु, तत्र जष्ट्वं भविष्यति, यतः भसौन्यायी अवकाशः नास्ति, अजादिप्रत्ययः परतः नास्ति, सुप् इत्यस्य सु अवशिष्यते, सः न अजादिः, अतः दद्
सु ददसु इत्यवस्थायां खरिचैतन्येन खरिपरजलाञ्चरः स्युः तच्च सूत्रमस्माभिः पूर्वं पठितमेव आसीत्। चर्त्वं भवति। अतः दत् सु दत्सु इति रूपं तत्र भवति। सम्यक्। ततः तत्र उच्यते पक्षे रामवत्। नाम यस्मिन् पक्षे दत् इति आदेशः न भवति तत्र दन्तशब्दस्य रामवत् रूपाणि तानि उक्तानि एव सर्वाणि भवद्भिः अपि श्रुतानि मनसि च आवृत्तानि स्युः एव। सप्तमी बहुवचने अपि तत्र दन्तेषु इति रूपं भविष्यति। तदभावपक्षे तु दत्सु इति रूपं भवति। एवं खलु। इति तत्र दन्तशब्दविषये कश्चन विशेषः एतावता अस्माभिः पठितः। अग्रे किं कथयति व्याख्याता? व्याख्याता क्व इङ्गितं करोति तत् पश्यामः। कथयति मास इति कथयति पद्दन्नो मास् एवं खलु। मास् इत्यस्य एव खलु क्रमः अग्रे। पद्दन्नो मास् पद् दत् नस् इति वर्तते खलु। आमां नस् इति शब्दोऽपि वर्तते। सः कुतः त्यक्तः? आं स्त्रीलिङ्गे सः वक्ष्यते प्रायः अग्रे। पद्दन्नो मास्। यतः तत्र नस् इति आदेशः कस्य स्थाने भवति? नासिका नैव निशा इति शब्दस्य स्थाने भवति। अतः तद् स्त्रीलिङ्गे वक्ष्यते इति कृत्वा सद्यः त्यक्तं। स्त्रीलिङ्गे तस्य निर्वचनं करिष्ये। यतः वयम् अद्यन्तपुल्लिङ्गशब्दान् एव खलु पठन्तः स्मः। अतः पद्दन्नो मास् इत्यस्मिन् सूत्रे अपि पुल्लिङ्गसम्बद्धाः ये शब्दाः वर्तन्ते तत्रापि पुल्लिङ्गतया ये शब्दाः अत्र सम्बद्धाः भवन्ति तेषामेव चर्चा करिष्यते। अतः नस् नासिकास्थाने नस् इति आदेशः भवति। तद्विषये सद्यः चर्चा न क्रियमाणा वर्तते। तद्विषये अग्रे वक्ष्यते। अतः एव सद्यः मासशब्दं प्रविष्टवान् ग्रन्थकारः। समीचीनम्। आम् तर्हि तत्र कथयति मासशब्दस्य स्यसि पद्दन् इति मास् इत्यादेशे रूपं। सम्यक्। तद् शसि परतः तत्र मास इति अकारान्तस्य स्थाने मास् इति सकारान्तः आदेशः भवति इति। एवं मास् इत्यादेशे रूपं कथयति मासशब्दस्य शसि इति मास् इत्यादेशे रूपं। किं रूपं? मासः इति रूपं। नाम द्वितीयाविभक्तेः द्विवचनान्तं तद्रूपं वर्तते यद् मूले उक्तं वर्तते मासः। यद्यपि मास इति अकारान्तस्य प्रथमाविभक्तेः एकवचने अपि तद्रूपं भवति तत्तु अस्ति एव खलु। परन्तु तत्तु द्वितीयाविभक्तेः बहुवचनान्तं वर्तते। अतः मासः मासौ मासाः इति प्रथमा। मासं मासौ द्वितीया का भविष्यति? मासः अर्थात् मास् इति आदेशपक्षे मासाम् इति। मासा मूले पश्यन्तु। मासा कथयति तृतीया एकवचनं तदेव। मास इति अकारान्तस्य मास् इति सकारान्तः आदेशः मास् टा इति प्रत्ययस्य आ इति अवशिष्यते। तत्र सः तेन सह युक्तः भवति शब्देन सह मासा इति रूपं सिद्धं भवति। पक्षे रामवत् मासेन इत्यपि रूपं भवति इत्यर्थः। सम्यक्। तृतीया द्विवचने कश्चन विशेषः तत्र उच्यमानः वर्तते। तत्र इङ्गितं करोति व्याख्याता। किं कथयति? ऋत्व इति। कथयति ऋत्व इति मास कथयति मास्भ्याम् इति स्थिते तदेव मूले कथयति खलु भ्यामि ऋत्वे यत्वे यलोपः माभ्याम् इत्यत्र विचारः क्रियमाणः अस्ति व्याख्यात्र। ऋत्वे इति नाम मास्भ्याम् इति स्थिते। सम्यक्। कथयति स्वादिषु इति पदत्वात् नाम स्वादिषु सर्वनामस्थाने इत्यनेन पदत्वं भवति। एवं खलु। मास् इत्यस्य पदसंज्ञा वर्तते। कथयति ससजुषोरुः इति रुः मूले उक्तं खलु ऋत्वं तस्य अयमर्थः। ससजुषोरुः इत्यनेन ऋत्वं भवति। का स्थितिः जाता? मारुभ्याम्। एवं खलु। ततः
कथयति भो भगो अगो अपूर्वस्य योषी इति तस्य यकारे अश् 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 परतः वर्तते खलु कः सः भ्यामः भकारः कथयति भो भगो इति तस्य यकारे एवं खलु का स्थितिः जाता मायिभ्यां सम्यक् भो कथयति हलिसर्वेषाम् इति तस्य लोपे हलिसर्वेषाम् इत्यनेन लोपः भवति माभ्यां कथयति माभ्यां माभिरिति रूपमित्यर्थः बहुवचने अपि तथैव माभ्यां माभिः इति रूपं भवति इति तु मास् इति आदेशपक्षे यदा तु अयमादेशो न भवति तदा तु तत्र किं रूपं द्विवचने मासाभ्यां बहुवचने मासैः इति च भवति समीचीनं कथयति इत्यादि नाम माभ्य इत्यादीनि अन्यानि अपि रूपाणि वक्तव्यानि मूले उक्तं खलु इत्यादिः माभिः इत्यादिः नाम माभ्यः इत्यादीनि अपि रूपाणि अत्र अवगन्तव्यानि इति भावः एवं खलु तर्हि तत्र चतुर्थी विभक्तेः एकवचने मास आदेशपक्षे मासे इति रूपम् आदेशाभावपक्षे मासाय द्विवचने माभ्यां मासाभ्यां बहुवचने माभ्यः मासेभ्यः चतुर्थी एवं खलु पञ्चम्यां मासः मासात् माभ्यां मासाभ्यां माभ्यः मासेभ्यः एवं रूपद्वयं सर्वत्र भविष्यति षष्ठी एकवचने मासः मासस्य द्विवचने मासोः मासयोः बहुवचने मासां मासानां सप्तमी एकवचने मासि आदेशाभावपक्षे मासे द्विवचने मासोः मासयोः बहुवचने कथयन्नस्ति व्याख्याता पश्यन्तु किं कथयति माससु सुपः सु इति खलु अवशिष्यते माससु इति स्थिते ऋत्वे खरवसानयोर्विसर्जनीयः इति विसर्गे खलु ऋत्वं कथं यतः स्वादिप्रत्ययः परतः भवति अतः स्वादिषु सर्वनामस्थाने इत्यनेन सूत्रेण यद् सद्यः एव पठितं मास् इत्यस्य स्थाने सकारस्य ऋत्वं मारु सु ऋत्वं भवति ससजुषोरुः इत्यनेन मारुसु तदनन्तरं खरवसानयोर्विसर्जनीयः विसर्गे न विसर्गः तस्य भवति माह सु एवं खलु तदा उच्यते वाशरि इति सत्त्वविकल्पः नाम वाशरि इत्यनेन सूत्रेण अत्र सत्त्वस्य विकल्पो भवति अतः रूपद्वयं मास्सु मासु इति मास् इति आदेशापक्षे रूपम् एतदादेशाभावपक्षे तु मासेषु इति रामशब्दवत् रूपं भविष्यति मासेषु इति तत्र प्रयोज्यं समीचीनम् ततः मासशब्दविषये अयं विशेषः सम्पन्नः अधुना अग्रे यूषशब्दविषये कथयन्नस्ति के शब्दाः त्यक्ताः तत्र अवधानं कुर्मः आम् तत्र निशाशब्दस्तु त्यक्तः ततः पूर्वं हृदशब्दः नैव नासिकाशब्दः त्यक्तः कुतः स्त्रीलिङ्गे अस्ति अतः कृत्वा स्त्रीप्रकरणे एव व्याख्यास्यते मासशब्दः स्वीकृतः पुल्लिङ्गः भवति इति कृत्वा हृदयशब्दः अपि त्यक्तः तस्य स्थाने हृद् इति आदेशः भवति कुतः सः नपुंसकलिङ्गे अतः सोऽपि सद्यः न स्वीक्रियते अग्रे पश्यन्तु सूत्रे कः शब्दः वर्तते कः आदेशः वर्तते निश् इति आदेशः सः कस्य स्थाने भवति निशा इत्यस्य स्थाने भवति सोऽपि न स्वीक्रियते सद्यः कुतः यतः स्त्रीलिङ्गे वर्तते अतः स्त्रीलिङ्गे कदाचित् उच्येत तद्विषये तदनन्तरं असन् इति आदेशः असृज् इत्यस्य शब्दस्य स्थाने भवति असृज् इति शब्दोऽपि स्त्रीलिङ्गे प्रायः अतः तस्य स्थाने असन् इति आदेशः भवति तदपि लिङ्गान्तरे भवति पुल्लिङ्गेन भवति इति कृत्वा सद्यः त्यज्यते अग्रे अस्ति यूषशब्दः पुल्लिङ्गे अकारान्तः तस्य स्थाने यूषन् इति आदेशः एतेन सूत्रेण भवति सः शब्दः अत्र वर्तते स्वीक्रियमाणः समीचीनम् तस्य शब्दस्य स्वीकरणात् प्राक् अत्र एकं सूत्रं पठिष्यते यतः तस्य शब्दस्य सिद्धिवेलायाम् अग्रे सूत्रम् अल्लोपो नः इति पठिष्यते तत्र
त्वं तत्र भस्य इति अधिकारस्य अपेक्षा भवति, अतः अयम् अधिकारः तत्र पठिष्यते। एतञ्च अधिकारं वयम् अग्रिमे पाठे एव पठिष्यामः। यूषशब्दविषये अपि विशेषं वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे एषः 49 पाठः अथवा 49 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।